पवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरी काक्षं सपान्तरश्रुति हरस्मृतिः सर्वविपत्तितारिणि गुरुस्मृतः सर्वसमृद्धिकारिणि अस्माकं सर्वेषां भगवद्भक्तानां करोनादिवैराणकृता सर्वत्वरपरिहारद्वारा मरणादिभयनिवृत्त्यर्थं क्षेमस्थैर्यविजया भयायुरारोग्यैश्वर्याभिवृद्ध्यर्थम् श्रीपेजावरमठाधीशानां श्रीविश्वेशतीर्थश्रीफ़् प्रेरणया कर्तुम् अकर्तुम् अन्यथा कर्तुं समर्थस्य श्रीभारतीरमणमुख्यप्राणान्तर्गत श्रीमहाविष्णु अनुग्रहसिद्ध्यर्थं यथा शक्ति यथा मृत्यु भगव भक्तेहि साकम श्री विश्वे तीर्थ श्री पादैहि स्वप्न सूचित श्री विष्णु सहस्रनाम स्तोत्र पारायणम नामत्रे मंत्रकम् च वयं सर्वे गुरुमह अनुज्ञां ओम असि श्री विष्णुर् दिव्य सहस्रनाम स्तोत्र महामंत्रस्य भगवान वेदस्य ऋषिः अनुष्टुप् श्री विश्वीमहादेवता श्री महाुप्रसाद सिद्धर पारायणे नमो भगवते वसुदेव विश्वाय नम <laughs> ओं विश्व विष्णुष्कारो भूतभौ भगवत् भूतकूतृद्भाो भूतात्मा भूतभव भूतात्मा परमा तमा चनुकानाम परमागतिः गति ही अव्ययपरुषता श्रीक्षेत्र द्वारा च योगो योगा विधाम नेता प्रधान पुरुषेश्वरः हा नारसिम्हा वपुष्टीमान केशव वपुरुषोत्कामा हा शरवा शरवा शिवस्थान भूतादरमिधिरो संभवो भावनुभरता प्रभा प्रभुरिश्वरा हा स्वयं भूशम्भुरादित्यः चतुरुत्तमः अप्रमेयो ऋषि पद्मना भूमरः प्रभुः विश्वकर्मामनुस्तस्तविष्टस्तविरोद्ध्रुवः अग्राहि शाश्वत कृष्णोर्लोहिताक्षः प्रदरधनः पवित्रं मङ्गलं परम् लीशा नक्षत्रा प्राणो ओम श्रेष्ठ रजा पति ही किरण नगर भोग गर भोग भो माता भोग मधुसूदना हाहा ईश्वरों विक्रमी धन्वी भीषणी विक्रमक्रमा हाहा अनुतामो दुराधर शक्रतक्षक्रतीरात्मावान सूर्यशरणम् शरमा विश्वरेता प्रजा भवा हाहा अहसमवचरो वार तत्त्यस्सर वधरेशना हाहा

ईश्वर भोजनम भोक्ता सहिष्णु हृदय दिदह अनघो विजयो देत विश्वयो निपुनर वसुहु उपेन्द्रव मनप्रम शुरमोगशु चिरूर्जितह नतेन्द्र संग्रह सरभोकृत आत्मानियमोयमह वेदतो इदसर योगी वीर मदवो मतुहु तीन्द्रियो महामायो महोत्साहो महाबलः महाबुबुद्धरमहावीर्यो महाशक्तिरमहाद्युतिः अनिर्देश्य वपुश्रीमानमीयात्मा महादृक महेश्वासो मही भरता श्रीनिवासः सत्ताङ्गतिः अनिरुद्धः सदानन्दो गोविन्दो गोविराम्पतिः हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभस्वः पद्मनाभप्रदपतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमा स्थिरः अजो अजोदर्मर्शनशास्त्रातात्मा सुरार्यः गुरुर्गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्विवाचस्पथिरुदारधी ग्रामणि ग्रामणी श्रीमान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षःसहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संभ्रमर्धनः अहसं विश्वभुविभु सत्कारता सक्तृतस धर दग्न नारायणो नरह ना असंखेयो प्रमियात्मा विशिष्ट शिष्ट ग्रच्छति हि सिद्धार्थ सिद्ध संकल्प सिद्धित सिद्धि साधुना ऋषाहि ऋषभो ऋष परेष वरधनु वरधमान विवक्तुति सागर सुबुदोधरो वाग्रो वसुदो वसु नैकूपो बृहद्रो पशिष्ट प्रकाशन ओदस्तेजो दुधिधर प्रकाशात्मा प्रतापन शुद्धस्पष्टाक्षर मंत्रस्तंद्रांशुर भास्कर अमृतां शूद्भवो भानुशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव भवन्नाथः पवनः पवनो नलः कामः काम प्रभुः युगादिकृद्युगावरतोऽनेकमायो महाशनः अदृश्यो व्यक्त रूपस्थ सहस्रजित नित इष्टो विशिष्ट शिष्टेष्ठ शिखंडी नहुषो वृष क्रोध क्रोध कृत्कता विश्व महीधर प्राण प्राण दो वासवाज अपाधिष्ठान प्रमत्ता प्रतिष्ठि स्कन्द वायुवानः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारशोरश्शोरजनेश्वरः अनुकूलशतावरतः पद्मी पद्मनि भीक्षणः पद्मनाभोरविन्दाक्षर महत्तिरुद्धो वृद्धात्मा महाक्षो गरुडध्वतः अथुलश्शरभो भीमस्समयज्ञो हवरहरिः सर्वलक्षणलक्षण्यो लक्ष्मीवाधमितिन्दयः विक्षरो रोहितो मार्गो हेतुर्धामोदरः सहः महीधरो महाभागो वेगवानमितजनः उद्भवक्षोभणो क्षोभणो देव श्रीगर्वः परमेश्वरः करणं कारणं करता विकरता गहनो गुहः व्यवसायो व्यवस्थानसंस्थानस्थानदोध्रुवः परद्यः परमस्पष्टस्तुष्टस्फुष्ट सुभीक्षणः रामो विरायः ीरशक्तिमतां श्रेष्ठो धर्मो धर्मविरुत्तमः वैकुण्ठ पुरुषः प्राणः प्राणतः प्रणवः पृथुः हिरण्यकरभष्यत्ज्ञो व्याप्तो वायुरधोक्षजः कृतस्तुर्शनकलः परमेष्ठीपरिग्रह उग्रसंवत्सरो दक्षो विष्णो विश्वदक्षिणः विस्तारस्तावस्ताण प्रमाण बीज व्यय अर्थो नर्थो महाकोशो तो महाको महाधन अनिर्विणस्तविष्टो भूधर्मयो महामक नक्षत्रेमिर नक्षत्री क्षम क्षाम समीहन सर्वदर्शी विमुक्तात्मा सर्वज्ञानं सुहृतस्तु होषसुहृत् मनोहरोदितक्रोधो वीरवरविदारणः स्वापनस्वपशो व्यापी नैकात्मा कृत वत्सरो वत्सरो वत्सी धरम कर धरम कर धरम ही सदा शक्ति धरम अभिन्नता सहस्राम शरविधा ताकर्ता लक्षणा हा गब्धस्त गब्धस्ते ने में सत्सत्सिम्हो महादेव देवेशो देवप्रत्युपु उत्तरोगो पत्र गोप्ताग्नानगम्य पुरातना हा शरीरीभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोम भौमृतपः सोमः सत्तमः विनयोजयः सत्यसुन्दोदाशाः स त्वता पतिः दीपो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हस्वाभाव्योचिता प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर् मातृविक्रमः महर्षिः कृतज्ञो मेधिनीपतिः त्रिपदस्तु दशाध्यक्षो महाशम्भरकृतान्तकृत महाबराो गोविन्दश्रुषेणः कनकाङ्गली गुह्यो गभीरोगहनो गुप्तश्चक्रगदाधरः वेधा स्वाङ्गोदितः कृष्णो दृढः सङ्गर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान्भगहानन्दीवनमालिहलायुधः आदित्यो ज्योतिरादित्यसहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुरदारुणो द्रविणः प्रदः दिवस्पृक् सर्वदृग्यासो वाचस् सामधृत्सामनिर्वाणम् भीषरम्भिषक संन्यासकृत्समश्शान्तो निष्ठा शान्तः परायणम् शुभाङ्गशान्तितः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतरगोप्ता वृषभाक्षो वृषप्रियः अनिवरति निवृत्तात्मा संक्षेप्ता क्षेमकृत्सिवः श्रीवत्स वत्स श्री श्रीवात्स श्रीपति श्रीमताम्बरः श्रीध श्रीश्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेयः श्रीमाल्लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्द पुरन्दरज्योतिरगणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्नसंशयः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतः स्थिरः भूषयो भूषणो भूतरविशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः कुम् नोमितविक्रमः कालनेमिनिहा वीरः शौर्योरिजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः काम देव काम बाल कामी का निर्देश धनंजयः विष्णु ब्रह्मण ब्रह्म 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 विवर ब्रह्म विब्राह्मणो ब्रह्मी ब्रह्मग्नो ब्राह्मण प्रिय महाक्रमो महाकज महोरघ महाकृतर महायज्वा महायज्ञो महा स्तव्यस्तवस्तोत्रं स्तुतिस्तोतारणप्रियः पूरयिता पुण्यपुण्यकीर्तिरनामयः मनोजवसतीर्थकरो वसुरेता वसुप्रदो वासुदेवो वसुरु वसुमनाहभिः सद्गतिः सत्कृतः सत्तासद्भूतः सत्परायणः सूरसेनो यः श्रेष्ठः भूतावासो वासो वासुदेवः सर्वासु सर वासु निलयो नलः दर्पः दर्पदो दृप्तो दर दृधरोध दर पराजितः विश्वमूर्तरमहामूर्तरदीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिः शतानः एको नैकस्य वः कः किं यत् लोकबंधरलोकनाथो लोकनाथो भक्त वत्सल सुवर्णवर्णो वरांगंदनांगदी वीरहाून्यो धृताशील चला अमा मन दो मो लोक स्वामी त्रिलोकृक सुमेध मेधजोधन्य सत्य मेधाधरा धर तेजो वृषोद्युतिधर सर्वशस्त्रृता प्रग्रहो निग्र प्रग्रहो निग्रहो व्यग्रो निकशृङ्गो गदाग्रजः चतुर् मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर् आवर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरादिहा शुभाङ्गो लोकसारङ्गस्तु तन्तुस्तन्तु वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृषक उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः कर्को वाचसनः शृङ्गीजयन्तः सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाशतो महागरतो महाभूतो महानिधिः

स्वस्ति दस्वस्ति कस्वस्ति स्वस्ति पुक्स्वस्ति दक्षिणः अरोद्रः कुण्डली चक्रीविक्रम्योर्जशासनः शब्दादिकः शब्दसह शिशिरश्चरिवरीकरः अक्रूरः पेजलो दक्षो दक्षिण क्षमिणा विद्वत्तमो वेतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरक्षण सु जीवन पर्यवस्थि अनंतो नीर्जित मनुरभया वह विदिशो व्यादिशो दिशा अनादर भूर्भुव लक्ष्मीसुवीरोचिरांग जन नोतन जन्मादर भीमो भीम पराक्रम

वनमाले गधीशाङ्गी शङ्के चक्रीजनन्दके श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाले गधीशाङ्गी शङ्के चक्री च नन्दके श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाले गधीशाङ्गी शङ्के चक्री च नन्दके श्रीमान्नारायणो विष्णुवासदेवोऽभिरक्षतो श्रीवासुदेवोऽभिरक्षतो श्रीरामो नच्युतान्तगोविन्दनामोच्चारणभेषजा नश्यन्ति सकलारोगा सत्यं सत्यं वदाम्यहम् अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः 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 अच्युताय नमः अनन्ताय नमः

अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन् नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय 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 नमः अच्युतानन्त गोविन्दनामोच्चारणभीषा नश्यन्ति सकलारोग नश्यन्ति सकलारोगसत्यं सत्यं वदाम्यहम् श्री राम जय राम जय जय राम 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 जय राम जय जय राम श्रीराम जय राम जय जय राम जय राम जय श्री राम जय राम जय राम श्रीराम जय राम जय जय राम जय राम जय जय राम श्रीराम जय राम जय जय राम जय राम जय जय राम జయ రామ జయ జయ రామ శ్రీరామ జీరా జయ రామ జయ జయ రామ రామ దుర్వరేవాసారోర పంచకూలం కృష్ణ ప్రదత్తాక్షయకూలం భవర్ణ వచ్చానుకూలంత మాలం హేమమాలు విష్స్ మూలం विविधोलीलम् भीष्मीविरोलं भुवने कपालम् भक्तालवालं प्रणमाखलं धामवरेण बद्धाकर्शन् भवान् भूमि रुपुण्यपातेभत्यपाचेतकलिं कलं हरे विभुण्डवित्यायमत्यसत्यः पारेक्षी लोहे प्रथमतनसंसादितसुधा हरिर्नैवागृह्णात्तान् किन्तु पयः पाया पायम् नवनीतञ्च समदन् प्रपेदेनो तृप्तिम्बत भगवतः पश्यत कृपां नमामि कृष्णम् प्रविलुप्ततृष्णम् स्मरामि बालं मनसा सदालं भजामि देवं दुरितो भदामं दयाभिरामं रीतं निगामं पञ्चमे कृष्णसेवा स्वीयवर्याय कृष्णसेवामहोत्सवे विश्वेशतीर्थयतिना नारचितं पद्यपञ्चकम् श्रीकृष्णार्पणमस्तु